हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे, सर्वत्र गोविंद नाम संकीर्तनम्। देवदानव गंधर्वैः सिद्ध्य विद्याधरैस्तथा अगम्यं परमं धाम वैकुंठं मुनिभिः नरैः विश्वसेनाधिभिर्नीतिः मुक्तिः च सगतूरिभिः। आस्ते हरिरचिन्त्यात्मा शिया भूम्या च नीलया, कोटिसूर्य प्रकाशोत्र सहस्रस्तंभ मंडपे, सहस्रपण संयुक्ते नागराज वरासने, मृदुलास्तरणे दिव्ये देवदेवो विराजति। शंखचक्रधर श्रीमान् वासुदेवश्चतुर्भुजः, प्रसन्न वदनो विष्णुः पद्मपत्राजते क्षणः, हारकंगण केयूर कुंडलाधि विभूषणः, राजद्रत्न किरीटस्येषी मत्कौस्तुभकंधरः, श्रीवत्सवक्षानित्य श्रीहे पीतांबरधर प्रभुः, वनमाली गदापाणिः वैनतेयादि सेवितः, कर्ता सर्वस्य लोकस्य सर्वदेव नियामकः, शास्ता सकल जीवानां सर्वकाम फलप्रदः, सर्वज्ञः सर्वशक्तस्य सर्वसाक्षी सनातनः, सर्वेश्वरः सर्वकर्ता सर्वस्वामी स्वयं प्रभुः, सर्वस्मात् परमः सर्वः सर्वस्यान्तर्बहिःस्थितः, परम ब्रह्मे परम ज्योतिः परम तत्त्वं परम पदम् परम ध्येयं परम ज्ञेयं परम प्राप्यं परम शिवम्। सदा पश्यन्ति यं देवाः मुक्ताः सन्यासिनो मलाः, सब्रह्मा सशिवस्येन्द्रः सोऽक्षरः परमस्वराट्, प्रद्युम्नो ब्रह्मरूपश्च जगत्सृष्टि विधायकः, अनिरुद्धो विष्णुरूपो जगद्रक्षण तत्परः, संकर्षणो रुद्ररूपो जगत्संहारकारकः, वासुदेव स्वयं ब्रह्म सर्वसाक्षी निरामयः, सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रवाद्, विराट सम्राट विश्वरूपो विश्वस्य अंतर्बहिःस्थितः, सूर्यमंडल मध्यस्थो द्वापसाप्त्वा जगत्पतिः, कर्मसाक्षी कालरूपः केशवादि स्वरूपदृग्, आधार सर्वलोकानां आदिकूर्म सनातनः, यस्य पृष्ठे जगत्सर्वं अचलं वर्तते क्रमात्, उद्धारको भुवश्चापि सर्वतः संप्लुतोदगात्, श्रीमान् आदिवराहोऽयं यज्ञरूपो जनार्दनः, उपेन्द्रो वामनश्चापि विष्णुरित्यभिविश्रुतः, सर्वे वेदा प्रशंसन्ति सर्वत्र यम् उरुक्रमम्, रामकृष्णादिरूपेण जगद्रक्षणतत्परः, व्यासादिमुनिरूपेण सर्वशास्त्र प्रकाशकः, धर्मात्मा धर्महेतुश्च धर्मस्य प्रभुरच्युतः, प्रतिष्ठाता च धर्मस्य सत्यधर्मपरायणः, वटपत्रसे कृष्णः सर्वसंहारकारकः, यस्य कुक्षौ जगत्सर्वं वर्तते सचराचरम्, सोऽयं सनातनो विष्णुः शेते क्षीराम्बुधौ हरिः। उपासते तत्र देवाः सिद्धाश्च मुनयस्तथा, शयानम् शेषपर्यङ्के पुराणपुरुषम् प्रवम्, योगनिद्रामीलिताक्षम् सर्वज्ञम् सर्वसाक्षिणम्, शुद्धस्फटिकसङ्कासम् द्विभुजम् पीतवाससम्, श्रीवत्सकौस्तुभधनम् शिया भूम्याचलालितम्, मन्दस्मितमुखाम्बोजम् मधुरस्वरभाषिणम्, मङ्गलम् मङ्गलानाम् च महान्तम् नगदामपि, ब्रह्मरुद्राधिभिः सेव्यम् कीर्तितम् नारदादिभिः, किरीटहालवलयनूपुर आदिविभूषणम्, आचानुबाहम् गोविन्दम् उपदानभुजान्तरम्, पद्मनाभम् परम् शान्तम् प्रभूणाम् प्रभुमीश्वरम्, सेवन्ते वैष्णवानित्यम् श्वेतद्वीपनिवासिनः, देवदान्तरसम्बन्धरहिताः शुद्धमानसाः, गायन्तो हरिनामानि नृत्यन्तः परमोत्सवाः, भजन्ते तम् भागवता भजनानन्द तत्पराः, संसारवासनामुक्ताः सन्ततम् कीर्तनप्रियाः, अन्योन्यप्रेमसंयुक्ताः कथामात्रैकजीवनाः, विनीता दोषरहिताः जितकामा जितेन्द्रियाः, सर्वेश्वरध्यानपराः सन्तक्तविषयान्तराः, आनन्दबाष्प सुस्निग्धाः पुलकाञ्चित विग्रहाः, तृप्यन्ति देहम् विस्पृत्य नामकीर्तन तत्पराः, तान् विलोक्य तथा भूतान् कदाचित् नारदो मुनिः, विस्मयम् परमम् प्राप्य स्वस्मिन् लज्जामवाप च, तादृशी नहि मे भक्तिरिति दुःखम् अवाप्यसः, नारायणमुपागत्य पप्रच्छ बदरीवने, नारायणो मुनिश्चापि नारदाय महर्षये, उवाच तेषाम् माहात्म्यम् श्वेतद्वीपनिवासिनाम्, परमैकान्तिनो ह्येते भजनानन्द तत्पराः, क्षीराब्दिशायिनम् विष्णुम् नित्यमेवम् उपासते, मोक्षेऽपि तेषाम् न प्रीतिः किमुत अन्यफले तथा, तस्मात् ते विष्णुशरणाः विमुखा देवतान्तरे, राजाधिराजपत्नीनाम् किमन्यैः पुरुषान्तरैः, एवम् हि विष्णुभक्तानाम् किमन्यैः देवतान्तरैः, अहोभाग्यम्
नारदेशां संप्राप्तं दर्शनं तवे अनन्य निष्ठया त्वंचे भज नारायणं प्रभुं इत्युक्तो नारदोऽप्येवं वासुदेव परायणः कीर्तयामास गोविंदं वसं बदरिकाश्रमे।